श्रीमात्रे नमः। पदन्यास क्रीडा परिचयम् इवारब्धु मनसः स्कलन्तस्ते खेलं भवन कलहं सा न जहति अतस्तेषां शिक्षां शुभग मणिमञ्जीर रणित छलात् आचक्षाणं चरण कमलं चारु चरिते। गतास्ते मञ्चत्वं द्रुहिण हरि रुद्रेश्वर भृतः शिवः स्वच्छच्छाया घटित कपट प्रच्छद पटः त्वदीयानां भासां प्रतिफलनराग अरुणतया शरीरी शृङ्गारो रसैव दृशां दो केशेषु प्रकृति सरल मन्दहसिते शिरीशाभा चित्ते दृशदुपल शोभा कुचतटे भृशं तन्वी मध्ये थुरुरसि जारोह विषये जगत्रातुं शंभोः जयति करुणा काचित् अरुणा कलंकः कस्तूरि रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिढितम् अतः त्वद्भोगेन प्रतिदिनम् इदम् रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारते अन्तःपुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानाम् असुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुला तव द्वारोपान्त स्थितिभिः अणिमाद्याभिर् अमराः
कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनाम् अचरमे कुशाभ्याम् आसङ्गः कुरवकतरोः अप्यसुलभः गिराम् आहुः देवीं द्रोहिणगृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीं अद्रितनयाम् तुरीया कापि त्वं दुरधिगम निस्सीम महिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी कदा काले मातः कथय कलितालक्तकरसं पिभेयं विद्यार्थी तव चरण निर्णे जनजलम् प्रकृत्या मुखानाम् अपि च कविता कारणतया कदा दत्ते वाणी मुखकमल ताम्बूल रसता सरस्वत्या लक्ष्म्या विधि हरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपित पशुपाश व्यतिकरः परानन्दा भिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधा सूतेः चन्द्रोपल जललवैः अर्घ्यरचना स्वकीयैः अम्भोभिः सलिलनिधि सौहित्यकरणम् त्वदीयाभिः वाग्भिः तव जननि वाचा स्तुतिरियम् इति श्रीमत् परमहंस
परिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छंकर भगवत कृतौ सौंदर्य लहरी संपूर्णा। समानीतः पद्भ्यां मणिमुकुरतां अंबरमणिः भयात् अस्यात् अन्तस्तिमितकिरण श्रेणिमसृणः दधाति त्वद्वक्त्रं प्रतिफलनं अश्रान्तविकचं निरातंकं चंद्रान निजहृदय पंकेरुहमिव। समुद्भूत स्थूल स्तनभर मुरश्चारुहसितं कटाक्षे कंदर्पः कतिचन कदम्बद्युतिवपुः हरस्य त्वद्भ्रान्तिं मनसि जनयन्ति स्म विमला भवत्या ये भक्ताः परिणतिरमीषाम् इयम् उमे। निधे नित्यस्मेरे निरवधिगुणे नीतिनिपुणे निराघातज्ञाने नियम परचित्तैकनिलये नियत्या निर्मुक्ते निखिल निगमान्तस्तुतिपदे निरातंके नित्ये निगमय ममापि स्तुतिमिमाम्। ॐ श्रीमात्रे नमः।